हरिवासुदेवाय श्रीमद्भागवत नवम स्कंद अथ चतुर्दशोध्याय श्रीशुक उवाच अथातः श्रूयतां राजन् वंश सोमस्य पावनः यस्मिन् नैलादयो भूपाः कीर्त्यन्ते पुण्यकीर्तयः सहस्रशिरसः पुंसो नाभिरद सरोरुहात् जातस्याशिषुतो धातु रत्रिः पितृसमो गुणैः तस्य दृग्भ्यो भवत्पुत्रः सोमोमृतमयः किल विप्रौषद्यूडु गणानां ब्रह्मणा कल्पितः पतिः स्वयजद्राजसूयेन विजित्य भुवनत्रयं पत्नीं बृहस्पतेर्दर्पा तारां नाम हरदबलात् यदासदेव गुरुणा याचितो भीष्ण सोमदात् नात्यज तत्कृते यज्ञे सुरदानव विग्रह शुक्रो बृहस्पतिर्द्वेषा दग्रहीत् सा सुरूपं हरो गुरुसुतं स्नेहात् सर्वभूतगणावृतः सर्वदेव गणोपेतो महेन्द्रो गुरुमन्वयात् सुरासुर विनाशोभूत् समरस्तारकामयः निवेदितोथाङ्गिरसा सोमं निर्भस्य विश्वकृत तारां स्वभर्त्रे प्रायच्छ दन्तर्वत्नी मवैत्पतिः त्यज त्यजाशु दुष्प्रज्ञे मक्षेत्रादाहितं परहे नाहं त्वां भस्मसात् कुर्यां श्रियं शान्ता निकः सति तत्याज व्रीडिता नातारा कुमारं कनकप्रभं स्पृहामाङ्गिरसक्रे कुमारे सोमयेव च ममायं न तवेत्युच्चैस्तस्मिन् विवदमानयः पप्रसुरिषयो देवा नैवोचे व्रीडिता तुषा कुमारो मातरं प्राह कुपितोलीकलञ्जया कलजया किं न वोचस्य सद्वृत्ते आत्मा वद्यं वदासु मे ब्रह्मतां रह आहूय समप्राक्षित् च सान्त्वयन् सोमस्य त्याहसनकै सोमस्तं तावदग्रहेत् तस्यात्मयो निरकृत बुध इत्यभिधां नृप बुद्ध्या गम्भीरया येन पुत्रेण पोडुराण मुदं ततपुरुरवाजज्ञे इलायां च उदाहृतः तस्य रूपगुण उदार्य शीलद्रविण विक्रमान् श्रुतोर्वशीन्द्रभवने गीयमानान् सुरर्षिणा तदन्तिकमुपेयाय देवी स्मर सरादिता मित्रावरुणयोः शाप दापन्न नरलोकतां निशम्य पुरुषश्रेष्ठ श्रेष्ठ कन्दर्पमिवरूपिणं धृतिं विष्टभ्य ललना उपतस्थे तदन्तिके सतां विलोके नृपतिर्हर्षेणोत्फुल्लोचनः उवाच श्लष्णया वाच देवीं हृष्टतनुरुह राजोवाच स्वागतं ते वरारोहे आस्यतां करवाम किं संभ्रमस्व मया साकं रतिर्नौ शाश्वतिः समः उर्वशी उवाच कस्यास्त्वयि न साध्येत मनोदृष्टिश्च सुन्दर यदङ्गान्तरमासाद्य च्यवते हरिरंशया एता पूरणगौराजन् न्यासौ रक्षस्व मानद संरंसे भवता साकं श्लाघ्यस्त्रीणां वरस्मितः कृतं मे वीरभक्ष्यं स्यान् न्यक्षे त्वान्यत्रमैथुनात् विवाससं तत्तथेति प्रतिपेदे महामनः अहो रूपमहो भावो नरलोकविमोहनं को न सेवेत मनुजो देवीं त्वां स्वयमागतां तया स पुरुषश्रेष्ठो रमयन्त्या यथार्हतः रेमेषुरविहारेषु कामं चैत्ररथादिशो रममाणस्तया देव्या पद्मकिञ्जल्कगन्धया तन्मुखां मोदमुमुषितो मुमुदेहर्गणान् बहून् उप अपश्यन्नुर्वशीमिन्द्रो गन्धर्वान् समनोदयद उर्वशीरहितं मह्य मास्थानं नातिशोभते तौपेत्य महारात्रे तमसि प्रतिपस्थिते उर्वश्या उरणौ जहृर्न्यस्तौ राजनि जाया निशम्या क्रन्दितं देवी पुत्रयोर्नियमानयोः हतास्म्यहं कुनाथेन न पुंसा वीरमानिना यद्विश्रम्भादहं नष्टा हृदापत्या च दशिभिः यस्येते निशीसंत्रस्तो यथा नारीदिवा पुमान् इति वाक्सायकैर्विद्ध प्रतोत्रैरिव कुञ्जरः निशी निस्त्रीं समादाय विवस्त्रोभ्यद्रवदृशा ते विसृज्योरणौ तत्र व्यद्योतन्त स्म विद्युतः आदाय मेषा वायान्तं नग्नमैक्षत सा पतिम् अहिलोऽपि शयने जाया मपश्यन् विमना इव तचित्तो विह्वल शोचन् बभ्रामोन्मतवन्महिं सतां वीक्षकुरुक्षेत्रे सरस्वत्यां च तत्सखिः पञ्च प्रहृष्टवदना
प्रासूक्तं पुरुरवा अहो जाय तिष्ठ तिष्ठ घोरे न त्यक्तुम अर्हसि मां त्वमद्याप्य निर्वृत्य वचांसि कृणवावहे सुदेहोऽयं पत त्यत्र देवि दूरं हृतस्तया घादन्तेन मृगा गृध्रा स्वत्प्रसादस्य नास्पदम् उर्वशी उवाच मामृथः पुरुषोऽसि त्वं मामृथः पुरुषोऽसि त्वं मा स्म त्वाद्युर्भृका इमे क्वापि सख्यं न वै स्त्रीणां वृकाणां हृदयं यथा स्त्रियो ह्य करुणः क्रूरा क्रूरा दुर्मर्षः प्रियसाहसः घ्नन्त्यल्पार्थेऽपि विश्रब्धं पतिं भ्रातरमपि तु विधाया लिक विश्रम्भ मग्ने सुत्यक्त सौहृदः नवं नवमभीप्सन्त्यः पुंसल्यः स्वैरवृतयः संवत्सरान्ते हि भवा नेकरात्रं महेश्वर बात्स्यत्यपत्यानि च ते भविष्यन्त्यपराणि भोः अन्तर्वत्नीम् उपालक्ष्य देवीं सप्रायपुरं पुनस्तत्र गतो अवदान्त उर्वशीं वीरमातरम् उपलभ्य मुदा युक्तः समुवास तया निशाम् अथैनम् उर्वशी प्राह कृपणं विरहातुरं गन्धर्वानुपधावेम स्तुभ्यं दास्यन्ति मामिति तस्य संस्तुवस्तुष्टा अग्निस्थालीं ददुरनिर्प उर्वशीं मन्यमानास्तां स्वबुद्ध्यत चरन् वने स्थालीं निश्य वने गत्वा गृहानाध्यायतो निशि त्रेतायां सम्प्रवृत्तायां मनसि त्रयवर्तत स्थाली स्थानं गतो स्वथं समीगर्भं विलक्षशः तेन द्वे अरणी कृत्वा उर्वशी लोककामया उर्वशी मन्त्रतो ध्यायन् नधरारणिमुत्तराम् आत्मानम् उभयोर्मध्ये यत्तत् प्रजननं प्रभो तस्य निर्मन्थना जातो जातभेदाभिभावशोः त्रयास विद्या आराज्ञ पुत्रत्वे कल्पिता स्त्रिवृत तेनायजत यज्ञेशं भगवन्त मधोक्षदम् उर्वशी लोकमन्वीक्षन् उर्वशी लोकमन्वीक्षन् सर्वदेवमयं हरिम् एक एव पुरा वेदः प्रणवः सर्ववाङ्मयः देवो नारायणो नान्य एकोऽग्निर्वर्ण एव च पुरुरवस एवासि स्त्रयी पुरुरवस पुरुरवस एवासि त्रयी त्रेतामुखे निर्व अग्निना प्रजया राजा लोकं गान्धर्व मे इवान् इति श्रीमद्भागवतमहाप्राणी नमस्कन्दे अहिलो पाख्यान् चौदशोऽध्याय श्रीहरये नमः श्रीकृष्ण गोविन्द हरे मुरारे हे नाथ नारायण वासुदेव जिह्वेऽपि वस्वामृतमेति देव गोविन्द दामोदर माधवेति गोविन्द गोविन्द हरे मुरारे गोविन्द गोविन्द मुकुन्द कृष्ण गोविन्द गोविन्द रथाङ्गपाणि गोविन्द दामोदर माधवेति